देवमात्रे नमः देवासुरपराय नमः देवासुरगुरवे नमः देवासुरनमस्कृताय नमः देवासुरमहामात्रा नमः देवासुरगणाय नमः देवासुरगणागरणे नमः देवादिदेवानं देवर्षे नमः देवासुरमहेश्वरान् सर्वदेवमयानं देवात्मने आत्मसंभवान् उदवीदिनं त्रिविक्रमान् वैदान् वीरजसे नमः नीरजसे नमः अमरान् नमः विद्यान् मस्तिशुरान् व्याघ्रान् देवस्यान् ऋषभान् विबुधान् अग्रवरान् सूक्ष्मान् सर्वदेवान् तपोमयान् सुयुक्तान् शोभनान् वज्रेन नमः प्रवासान् प्रभान् गृहान् कान्तान् निजाय स्वर्गान् पवित्रान् सर्वभावनान् शृङ्गिने नमः शृङ्गप्रियान् बभ्रवे नमः निरामयान् विरामान् सूर्यगणान् विरामान् सर्वसाधनान् विश्वदेवान् हरिणान् ब्रह्मवर्चस्वे नमः स्थावराणां पदे नमः नियमेन्द्रवर्धनान् सिद्धभूतार्थान् मचिन्त्यान् सप्तव्रतान् सुजैन मृतादीपान् परस्मै नमः ब्रह्मणे नमः विमुक्तान् मुक्ततेजसे नमः श्रीमते नमः श्रीवर्धनान् जगते नमः संसारान् निर्गुणान् सगुणान् कुबेरेश्वरान् प्रमेयान् विनाशान् गन्धकेशान् ज्येष्ठेश्वरान् व्याघ्रेश्वरान् अविमुक्तान् कपालमोचनान् ब्रह्मेश्वरान् नरेश्वरान् दिवदाशेश्वरान् जयगीशेश्वरान् कामराजान् रत्नेश्वरान् मुक्तिदान् सनातनान् शर्वेश्वरान् वीरेश्वरान् अन्तकेश्वरान् गुक्षान् दग्धेक्षान् गन्धवेक्षान् भीमेश्वरान् लोकनाथान् श्रीनयनान्